अथ षट्पञ्चाशत्तमोऽध्यायः श्रीशुक उवाच सत्राजितः स्वतनयाम् कृष्णाय कृतकिल्बिषः स्यमन्तकेन मणिना स्वयमुद्यम्य दत्तवान् राजोवाच सत्राजितः किमकरोद् ब्रह्मन् कृष्णस्य किल्बिषम् स्यमन्तकः कुतस्तस्य कस्माद्दत्ता सुता हरेः श्रीशुक उवाच आसीत् सत्राजितः सूर्यो भक्तस्य परमः सखा प्रीतस्तस्मै मणिं प्रादात् सूर्यस्तुष्टः स्यमन्तकम् स तं बिभ्रन् मणिं कण्ठे भ्राजमानो यथा रविः प्रविष्टो द्वारकां राजंस्तेजसा नोपलक्षितः तं विलोक्य जना दूरात् तेजसा मुष्टदृष्टयः दिव्यतेक्षैर्भगवते सशंशुः सूर्यशङ्किताः नारायण नमस्तेऽस्तु शङ्खचक्रगदाधर दामोदरारविन्दाक्ष गोविन्दयदुनन्दन एष आयाति सविता त्वां दिदृक्षुर्जगत्पते मुष्णन् गभस्ति चक्रेण नृणां चक्षूंषि तिग्मगुः नन्वन्विच्छन्ति ते मार्गम् त्रिलोक्याम् विबुधर्षभाः ज्ञात्वाद्य गूढम् यदुषु द्रष्टुम् त्वाम् यात्यजः प्रभो श्रीशुक उवाच निशम्य बालवचनम् प्रहस्याम्बुजलोचनः प्राहनासौ रविर्देवः सत्राजिन्मणिना ज्वलन् सत्राजित् स्वगृहं श्रीमत् कृतकौतुकमङ्गलम् प्रविश्य देवसदने मणिं विप्रैर्न्यवेशयत् दिने दिने स्वर्णभारा नष्टौ स सृजति प्रभो दुर्भिक्षमार्यरिष्टानि सर्पाधिव्याधयो शुभाः न सन्ति मायिनस्तत्र यत्रास्तेऽभ्यर्चितो मणिः स याचितो मणिं क्वापि यदुराजाय शौरिणा नैवार्थकामुकः प्रादाद् याञ्चाभङ्गमतर्कयन् तमेकदा मणिं कण्ठे प्रतिमुच्य महाप्रभम् प्रसेनो हयमारुह्य मृगयाम् व्यचरद्वने प्रसेनम् सहयम् हत्वा मणिमाच्छिद्य केसरी गिरिम् विषञ्जाम् भवत निहतो मणिमिच्छत सोऽपि चक्रे कुमारस्य मणिम् क्रीडनकम् बिले अपश्यन् भ्रातरम् भ्राता सत्राजित् पर्यतप्यत प्रायः कृष्णेन निहतो मणिग्रीवो वनम् गतः भ्राता ममेति तच्छ्रुत्वा कर्णे कर्णेञ्जपञ्जनाः भगवांस्तदुपश्रुत्य दुर्यशो लिप्तमात्मनि मार्ष्टुम् प्रसेन पदवी मन्वपद्यत नागरैः हतम् प्रसेनमश्वम् च वीक्ष्य केसरिणा वने तम् चाद्रिपृष्ठे निहत मृक्षेण ददृशुर्जनाः ऋक्षराजबिलम् भीम मन्धेन तमसावृतम् एको विवेश भगवानवस्थाप्य बहिः प्रजाः तत्र दृष्ट्वा मणिश्रेष्ठम् बालक्रीडनकम् कृतम्
हर्तुम कृतमतिस्तस्मिन्नवतस्थेर्भकान्तिके तमपूर्वं नरं दृष्ट्वा धात्री चुक्कोशभीतवत् तच्छ्रुत्वाभ्यद्रवत् क्रुद्धो जाम्बवान् बलिनाम्बरः स वै भगवता तेन युयुधे स्वामिनात्मनः पुरुषं प्राकृतं मत्वा कुपितो नानुभाववित् द्वन्द्वयुद्धं सुतुमुला मुभयोर्विजिगीषतोः आयुधाश्मद्रुमैर्दोर्भिः क्रव्यार्थेष्येनयोरिव आसीत्तदष्टाविंशाः मितरेतरमुष्टिभिः वज्रनिष्पेषपरुषै रविश्रममहर्निशम् कृष्णमुष्टिभिनिष्पात निष्पिष्टाङ्गोरुबन्धनः क्षीणसत्त्वः स्विन्नगात्र स्तमाहातीव विस्मितः जाने त्वां सर्वभूतानां प्राण ओजः सहो बलम् विष्णुं पुराणपुरुषं प्रभ विष्णुमधीश्वरम् त्वं हि विश्वसृजां स्रष्टा सृज्यानामपि यच्च सत् कालः कलयतामीशः पर आत्मा तथात्मनाम् यस्येष दुत्कलितरोषकटाक्षमोक्षैर्वर्त्मादिशत् क्षुविथनक्रतिमिङ्गिलोब्धिः सेतुः कृतः स्वयश उज्ज्वलिता च लङ्का रक्षः शिरांशि भुवि पेतुरिषु क्षतानि इति विज्ञात विज्ञान मृक्षराजानमच्युतः व्याजहार महाराज भगवान् देवकी सुतः अभिमृश्यारविन्दाक्षः पाणिना शङ्करेण तम् कृपया परया भक्तम् प्रेम गंभीरया गिरा मणिहेतोरिह प्राप्त वयमृक्षपते बिलम् मिथ्याभिशापं प्रमृजन्नात्मनो मणिना मुना इत्युक्तः स्वां दुहितरं कन्यां जाम्बवतीं मुदा अर्हणार्थं स मणिना कृष्णायोपजहारः अदृष्ट्वा निर्गमं शौरेः प्रविष्टस्य बिलं जनाः प्रतीक्ष्य द्वादशाहानि दुःखिताः स्वपुरं ययुः निशम्य देवकी देवी रुक्मिण्या नगदुन्दुभिः सुहृदो ज्ञातयो शोचन् बिलात् कृष्णमनिर्गतम् सत्राजितं शपन्तस्ते दुःखिता द्वारकौकसः उपतस्थुर्महामायां दुर्गां कृष्णोपलब्धये तेषां तु देव्युपस्थानात् प्रत्यादिष्टाशिषास च प्रादुर्बभूव सिद्धार्थः सदारो हर्षयन् हरिः उपलभ्य ऋषिकेशं मृतं पुनरिवागतम् सह पत्न्या मणिग्रीवं सर्वे जातमहोत्सवाः सत्राजितं समाहूय सभायां राजसन्निधौ प्राप्तिं चाख्याय भगवान् मणिं तस्मै न्यवेदयत् स चातिब्रीडितो रत्नं गृहीत्वा वाङ्मुखस्ततः अनुतप्यमानो भवन मगमत् स्वेन पाप्मना।
सोऽनुध्यायंस्तदेवाघं बलवद्विग्रहाकुलः कथं मृजाम्यात्मरजः प्रसीदेद्वाच्युतः कथम् किं कृत्वा साधुमह्यं स्यान्नाशपेद्वाजनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपम् दास्ये दुहितरं तस्मै स्त्रीरत्नं रत्नमेव च उपायोऽयं समीचीनस्तस्य शान्तिर्न चान्यथा एवं व्यवसितो बुद्ध्या सत्राजित् स्वसुतां शुभां मणिं च स्वयमुद्यम्य कृष्णायोपजहारः तां सत्यभामां भगवानुपयेमे यथाविधि बहुभिर्याचितां शील रूपौदार्यगुणान्विताम् भगवानाहनमणिं प्रतीक्षामो वयं नृप तवास्तां देवभक्तस्य वयं च फलभागिनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्यमन्तकोपाख्याने षट्पञ्चाशत्तमोऽध्यायः।